वेलकम टू दैवास् दैवीगम श्री श्रीमते रामानुजाय नमः श्रीमते महादेशिकाय नमः श्री, श्री, श्री गोतास्तुतिहि श्रीमान श्रीघोतास्तुतिः श्रीमान्वेङ्कटनातार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां हृदि श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षा क्षमां करुणया कमलामि वान्यां गोदामनन्यशरणशरणं प्रपद्ये श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामि वान्यां गोदामनन्यशरणशरणं शरना प्रपद्ये वैदेशिकश्रुतिगिराम् अपि भूयसीनां वर्णेषु मातिमहिमानहि मादृशां ते इत्थं विधन्तमपि मां सहसैव गोदे मौनद्रुहोमुकरयन्ति गुणास्त्वदीयाः त्वत्प्रेयश्रवणयोरमृतायमानाम् तुल्यां त्वदीयमनिनूपुरषिञ्जितानां गोधे त्वमेव जननि त्वदभीष्टवार्हां वाचं प्रसन्नमधुरा मम संविदेही कृष्णान्वयेन दधतीं यमुनानुभावम् तीर्थैर्यथावदवगाह्य सरस्वतीं ते गोदेविकस्वरधियां भवति कटाक्षात् वाचस्फुरन्तीमकरन्दमुचः कवीनाम् अस्मादृशाम् अपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिधाम्ना तन्त्री निनादमधुरैश्च गिरां निगुम्बैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव समुनिः कविसार्वभौमः गोधे किमद्भुतमिदं यदमीश्व दन्ते वक्त्रविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोधे भक्तिं निजां प्रणय भावनयागृणन्तः उच्चावचैर्विरहसङ्गमजैरुधन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वधीयाः मातः समुत्थितवती मदिविष्णुचित्तम् विश्वोपजीव्यमममृतं वचसा दुहानां तापच्चिदं हि मूर्तिमन्यां सन्तः पयोति दुहितुः तातस्तुते मधुभिदस्तु तिलेशवश्यात् कर्णामृतैस्तुतिशतैरनवाप्तपूर्वम् त्वन्मौलिगन्धशुभकामुपहृत्य मालां लेबे महत्तरपदानुगुणं प्रसादं दिक्दक्षिणापि परिभक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिता कटाक्षाः प्रायेण देवि व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथिप्रभृतयो अपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरतः कथं ते चातः स्वयं वरपतिः पुरुषः पुराणः एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीं पत्युस्तवेश्वरिमितः प्रतिघातलोलाः बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयं कमापि रागान्वितापि ललितापि घुणोत्तरापि मौलिस्रजा तव मुकुन्दकिरीटभाजा गोदे भवत्य धरिता खलु वै जयन्ती त्वन्मौलिधामनिविभोषिरसा गृहीते स्वच्छन्दकल्पितसपीति रसप्रमोदाः मञ्जुस्वनामधुलिको विदतुस्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषं विश्वायमानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालां चूडापदेन परिगृह्य तवोत्तरीयं मालामपि त्वदलकैरदिवास्य धत्ताम् प्रायेण रङ्गपतिरेशभिभर्ति गोते सौभाग्यसम्पदभिषेकमहाधिकारं तुङ्गैरकृत्रिमघिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति आमोदमन्यमधिगच्छ मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः तुङ्गैरकृत्रिमघिरस्वयमुत्तमागैः यं सर्वगन्ध इति सादरमुद्वहन्ती आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवा दधति त्वदीयाः आकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्यो नमाल्यपरिवृतिम् अभिष्टवन्तः वाचालयन्ति वसुधे रसिका स्त्रिलोकीं न्यूनाधिगत्वसमताविषयैर्विवादैः दूर्वाधलप्रतिमया तव देहकान्त्या घोरोचनारुचिरया चरुचेन्दिरायाः आसीदनुज्जितशिकावलकण्ठशोभं माङ्गल्यधं प्रणमता मधुवैरिघात्रं धूर्वाधलप्रतिमया तव देहकान्त्या घोरोचनारुचिरया च रुचेन्दिरायाः आसीधनुज्जितशिकावलकण्ठशोभं माङ्गल्यधं प्रणमता मधुवैरिघात्रम् अर्च्यं समर्च नियमैर्निगमप्रसूनैः नातं त्वया कमलया च मातश्चिरं निरविशन्निजमाधिराज्यं मान्यामनु प्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽपि अभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्दिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मपिदानिदानं दानिदानं रङ्गे तडित् गुणवतो रमयैव गोधे कृष्णाम्बुधस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विशविनाशसुधा नदीं त्वां सन्तः प्रपद्य शमयन्ति अचिरेण तापान् जातापरादमपि माम् अनुकम्प्य गोदे गोत्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टभयोदरापि शतमकमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहिता पिस्रग्भरा कृष्टनाता गोदा विलसत हृदय गोद विष्णुचित्ता शतमकमणला चारुकस्ता स्तन भर नंगी सांद्रवात्सल्य सिंधु अलक विता्रभराता विलसतु विष्णु चित्तात्म जानक इति विकसितभक्तेः उत्थितां वेङ्कटेशाद् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्यः श्रीमतोरङ्गभर्तुः चरणकमलसेवां शाश्वतीम् अभ्युपैष्यन् इति श्रीवेदान्तदेशिकविरचिता गोतास्तुतिः கவிதார்கிகம்ஹாய கல்யாண ஸ்ரீமதே ஸ்ரீமதேவேங்கடேஷாய வேதாந்த குரவே நமக வேயர் வேயற்புகல் வில்லிபுத்தூராடிபூரம் மேன்மேலும் விளங்கவிட்டு சித்தன் தூய திருமகளாய் வந்து அரங்கனார்க்கு துளாய் மாலை முடிசூடிக் மாதே நேயமுடன் திருப்பாவை பாட்டாரைந்தும் நீ உரத்த தையொரு திங்கட்பாமாலை ஆய புகழ் நூறுடன் நாற்பத்தி மூன்றும் அன்புடனே அடியேனுக்கு அருள் செய் நீயே ஆண்டாள் திருவடிகளே சரணம் ஸ்ரீரங்கமன்னார் திருவடிகளே சரணம் ஆழ்வார் திருவடிகளே சரணம் எம்பெருமான் ஜீயர் திருவடிகளே சரணம்